सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। तत्किञ्चन गुरुकुलं। तत्र कश्चित् महागुरुः निवसति स्म। तस्य अन्तिके नानाप्रदेशेभ्यः समायाताः 5 शिष्याः अध्ययनं कुर्वन्ति स्म। तेषु कश्चन अन्धः सन् अपि महता यत्नेन अध्ययनं करोति स्म। एकदा स्वशिष्यान् उद्दिश्य गुरुः अपृच्छत्, अस्मिन् जगति बलवत्तमं वस्तु किं स्यात् इति। शिष्याः सर्वे मुहूर्तं यावत् अचिन्तयन्। ततः कश्चन शिष्यः अवदत्, शस्त्रम् इति। तत् श्रवणसमनन्तरम् एव द्वितीयः तस्य उत्तरं खण्डयन् अवदत्, अयः एव बलवत्तमं वस्तु इति। यतः काष्ठताम्रादीनां भञ्जनम् अयसा कर्तुं शक्यम् इति तर्कः आसीत् तस्य। अग्निना अयः अपि द्रवीकर्तुं शक्यते, अतः अग्निः एव बलवत्तमं वस्तु इति कथयता तृतीयेन शिष्येण द्वितीयस्य वादः खण्डितः। तदा चतुर्थः शिष्यः अवदत्, जलम् अग्निं शमयितुं शक्नोति, तर्हि जलमेव परमं बलवत्तमं वस्तु इति। एवं शिष्याणां वादे वर्धमाने सत्यपि गुरुः किमपि न अवदत्। ततः क्षणाभ्यन्तरे सर्वैः मौनम् आश्रितम्। अन्धशिष्यः किम् उत्तरं वदेत् इति गुरोः अपि कुतूहलम् आसीतेव। तावता अन्धशिष्येण कथितं, बाह्यजगति अस्मिन् स्युः नैकानि बलवत्तमवस्तूनि, किन्तु तेषां सर्वेषां भौतिकवस्तूनाम् अपेक्षया नितरां बलवत्तमं च भवति दृढसङ्कल्पः। अयं शस्त्रं निगृह्णाति, अयः द्रवीकरोति, अग्निं शमयति, जलञ्च बाष्पीकृत्य आकाशं प्रति प्रेषयति इति। अनेन उत्तरेण अन्धे शिष्ये विद्यमानः दृढसङ्कल्पः कियान् बलिष्ठः स्यात् इति गुरुणा अवगतम्।